जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापाग्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरार्णवसमुद्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं तरुणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियाङ्गुकलिकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाङ्गनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् समाहितं दिदिवाव यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यम् अतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाताः पीडास्तस्कराग्निसमुद्भवा तस्सर्वाः प्रशमं शान्ति व्यासो ब्रूतेन संशयः इति श्रीव्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णम्।